शिक्षा पाठ्यक्रमान्तर्गतस्य चतुर्थपाठस्य सन्धिविषयम् अवगच्छामः। तत्र सन्धिः अस्ति अनुनासिकसन्धिः। अनुनासिकसन्धिः अनुनासिकः इत्युक्ते पञ्चमः वर्णः। वर्गीयव्यञ्जनस्य अन्तिमम् अक्षरं यद् भवति तद् अनुनासिकः भवति। यथा ङ, ञ, ण, न, म। एतेषामेव अन्तिमम् अक्षरं यदस्ति तेषां नाम अनुनासिकः इति। अत्र पश्यामः कथं भवति एषः सन्धिः। पूर्ववर्णः यदि वर्गीयव्यञ्जनम् अस्ति, यत्किमपि वर्गीयव्यञ्जनम् अस्ति, तदनन्तरम् अनुनासिकः अस्ति कश्चित् वर्णः, तर्हि पूर्ववर्णस्य स्थाने अनुनासिकः भवति। अत्र प्रकारद्वयमस्ति। अत्र विकल्पः अपि भवति, निश्चयेन अपि भवति। विकल्पः नाम पूर्वतनरूपमपि भवति, परिवर्तितरूपमपि भवति। निश्चयेन इत्युक्ते निश्चयेन परिवर्तितरूपम् एव भवति, इत्युक्ते अनुनासिकः एव भवति। यथा प्रथमम् उदाहरणमस्ति वाक् नियमः। अत्र पूर्ववर्णे क इति वर्गीयं व्यञ्जनम् अस्ति, तदनन्तरम् अनुनासिकवर्णः अस्ति। यः अनन्तरवर्णः अस्ति, परवर्णः अस्ति, एषः अनुनासिकः। अतः एतादृशी स्थितिः यदा भवति तदा पूर्ववर्णस्य स्थाने अनुनासिकः भवति, ङ इति भवति। विकल्पः अस्ति इति कारणेन पूर्ववत् स्थितिः अपि भवति। यदा पूर्ववत् स्थितिः भवति तदा जस्तुसन्धिः भवति, तृतीयवर्णः भवति। एवं रूपं सम्भवति वाक् नियमः, वाङ् नियमः। एतत् रूपद्वयमपि भवति। यदा अत्र पदान्तः वर्गीयव्यञ्जनं भवति तदा विकल्पः अस्ति। इत्युक्ते पूर्ववर्णे यदि पदान्तम् अस्ति, वर्गीयव्यञ्जनं यदि पदान्तम् अस्ति तर्हि तथा भवति। यदि तथा नास्ति अन्यप्रकारः अस्ति। उदाहरणार्थं परवर्णे यदि कश्चन प्रत्ययः अस्ति, ततः पूर्वं काचित् प्रकृतिः भवति, नाम कश्चन शब्दः भवति, संज्ञा भवति, अनन्तरं प्रत्ययः भवति। उदाहरणार्थम् अत्र मयम् इति प्रत्ययः अस्ति। तत्र यदि आरम्भवर्णः अनुनासिकः अस्ति, ततः पूर्वं एतत्र चित् इति तस्य दकारः वर्गीयव्यञ्जनम् अस्ति, तर्हि तत्र निश्चयेन अनुनासिकः एव भवति, तत्र विकल्पः नास्ति। अत्र दकारस्य स्थाने नकारः भवति। चिद् मयं, चिन्मयम्। अत्र विकल्पः नास्ति, अत्र निश्चयेन सन्धिः करणीयः एव। तथैव तत् मात्रम्, मात्रमपि कश्चन प्रत्ययः अस्ति। तत्र प्रत्ययस्य आरम्भमकारः अनुनासिकः अस्ति, अतः पूर्ववर्णे दकारः इति व्यञ्जनवर्णः अस्ति। अतः दकारस्य स्थाने नकारः भवति। तन्मात्रम्, अत्र वाङ्मयः, वाङ्मयं, यथा संस्कृतवाङ्मयं, वाक्मयं, वाङ्मयम् इति अस्ति। अत्र ककारः अस्ति, वर्गीयव्यञ्जनम् अस्ति, तदनन्तरं मकारः अस्ति। इदानीं भवन्तः वदन्तु, अत्र इदानीं विकल्पः भविष्यति अथवा निश्चयेन सन्धिः भविष्यति? अत्र विकल्पः न भवति, निश्चयेन सन्धिः भवति। किमर्थं? मयम् इति प्रत्ययः अस्ति, तस्य आरम्भमकारः अनुनासिकः अस्ति, अतः वाङ्मयम्। अत्र कदाचित् उच्चारणदोषकारणेन अत्र वयं लेखनदोषमपि कुर्मः। यथा बहवः एवं लिखन्ति, एतत् लेखनं
दोषपूर्णम् अस्ति, एवं न लेखनीयं। वस्तुतः अत्र ककारः अस्ति, ककारस्य स्थाने ङ इति जातमस्ति, अतः वाङ्मयम् एषः दोषः उच्चारणकारणेन भवति। एतस्य उच्चारणं वयं वाङ्ग इति अशुद्धम् उच्चारणम् अस्ति, एतत् न करणीयं। वाङ्मयं, वाङ्मयं, ककारस्य स्थाने गकारः जातः अस्ति, एषः गकारः कदापि न लेखनीयः, एषा जागरूकता। अत्र पुस्तकस्थानि उदाहरणानि वयं पठामः, अवगच्छामः च। अनुनासिकसन्धिः। जगन्नाथस्य मन्दिरं पुर्याम् अस्ति। अत्र जगन्नाथस्य आरम्भे तकारः अस्ति, तदनन्तरं परवर्णे नकारः अनुनासिकः अस्ति, अतः पूर्ववर्णस्य स्थाने अनुनासिकः नकारः भवति। जगन्नाथस्य मन्दिरं पुर्याम् अस्ति। एवमेव षण्मुखः शिवस्य पुत्रः। षट्मुखः, षण्मुखः, पूर्ववर्णस्य टकारस्य अनुनासिकः नकारः जातः। किमर्थम्? अग्रे अनुनासिकः मकारः अस्ति। दिङ्नागाः नाम दिग्गजाः। दिक्नागाः, दिङ्नागाः, अत्र ककारस्य स्थाने ङ इति अनुनासिकः जातः अस्ति। सर्पः त्वङ्मोचनं करोति। त्वक् मोचनं, त्वङ्मोचनम्, अत्र ककारस्य स्थाने अनुनासिकः ङकारः जातः अस्ति। मन्निवासः इतः अतिनिकटे एव अस्ति। मत् निवासः, मन्निवासः, अत्र पूर्ववर्णस्य तकारस्य अनुनासिकः नकारः जातः, यतः निवासः इत्यत्र नकारः अनुनासिकः अस्ति। बृहन्नगरम् एतत्। बृहत् नगरं, बृहन्नगरम्, अत्र तकारस्य अनुनासिकः नकारः जातः अस्ति। यद् भवता उक्तं तन्न रोचते मह्यं। तत् न, तन्न इति अत्र आरम्भतकारस्य अनुनासिकः तकारः जातः अस्ति। दुर्गतानाम् उन्नयनम् अस्माकं कर्तव्यम्। उत्नयनम्, उन्नयनम्, अत्रापि तकारस्य अनुनासिकः जातः अस्ति। संस्कृतवाङ्मयं बहु विस्तृतम् अस्ति। संस्कृतवाक्मयं, संस्कृतवाङ्मयम्, अत्र ककारस्य अनुनासिकः ङकारः जातः। तन्नाम इति पदं तेन बहुधा प्रयुज्यते। तत् नाम, तन्नाम, अत्रापि तकारस्य अनुनासिकः नकारः जातः अस्ति। अत्र अभ्यासः अस्ति। अभ्यासे सन्धिपदं दत्तम् अस्ति, तस्य सन्धिविच्छेदः करणीयः। यथा त्वन्निवासः इति सन्धिपदमस्ति, तत्र अस्माभिः सन्धिविच्छेदः करणीयः। त्वत् निवासः, त्वन्निवासः, त्वत् इति तकारः अत्र भविष्यति। एवमेव सन्नमनं, सत् नमनं, सन्नमनम्, अत्रापि तकारः इति भविष्यति। एवमेव वयं सर्वाणि उदाहरणानि वयं विलिख्य आत्मनः परीक्षणं कर्तुं शक्नुमः। द्वितीये सन्धिविच्छेदः दत्तः अस्ति। अस्माभिः सन्धियुक्तं पदं लेखनीयम् अस्ति। यथा सकृत् निवेदनम् इति अस्ति। अत्र तकारः अस्ति, एषः वर्गीयव्यञ्जनम् अस्ति। तदनन्तरम् अनुनासिकः नकारः अस्ति, अतः पूर्वतनवर्णस्य तकारस्य अनुनासिकः नकारः भविष्यति। अनुनासिकः, अतः सकृत् निवेदनं, सकृन्निवेदनम् इति भविष्यति। एवमेव अत्र वयम् उदाहरणानि
परिशील्य वयं पुनः उत्तरमालातः स्वस्य उदाहरणानि मेलयित्वा वयम् आत्मनः निरीक्षणं कुर्मः। अस्मिन् पाठे अपरः सन्धिः अस्ति नमुडागमसन्धिः। अत्र किञ्चित् ध्यानेन शृण्वन्तु। नमुडागमसन्धिः। अत्र एतावत्पर्यन्तं सन्धौ सर्वदापि पूर्ववर्णः, परवर्णः, तदनन्तरम् आदेशः भवति स्म, नाम नूतनवर्णः परिवर्तितः भवति स्म। अत्र यः वर्णः भविष्यति सः कस्यचित् स्थाने न भविष्यति, अपि तु पूर्ववर्णस्य अथवा परवर्णस्य मध्ये वा पार्श्वे वा तत्र आगमिष्यति। पूर्ववर्णः अपि तिष्ठति, परवर्णः अपि तिष्ठति, अन्यत् नूतनः कश्चित् वर्णः आगमिष्यति। अतः आगमसन्धिः इति अस्ति। संस्कृते व्याकरणे आगमः आदेशः इति शब्दद्वयमस्ति। आदेशः शत्रुवत् भवति। वयं लोकव्यवहारे अपि पश्यामः, यदा शत्रुः भवति, यदि कश्चन आसन्दः अस्ति, तत्र शत्रुः अस्ति चेत् सः कथम् इच्छति इत्युक्ते अहम् उपविशामि, अपरः कोऽपि न उपविशति, साक्षात् तस्य स्थाने। आदेशः नाम शत्रुवत् भवति। एकस्य वर्णस्य स्थाने अपरः उपविशति, पूर्वतनवर्णः न भवति। किन्तु आगमः कथं भवति इत्युक्ते मित्रवत् भवति। यथा मित्रमस्ति, आसन्दे अहम् उपविशामि, मम मित्रम् आगच्छति चेत् मम पार्श्वे उपविशति। एवम् अत्र सन्धिक्रमे अपि आगमः भवति। अत्र नमुट् आगमः इति अस्ति। नमुट् इत्यस्य तात्पर्यं वर्णत्रयम् अस्ति। न, न, न इत्युक्ते एतस्मिन् सन्धौ न अथवा ण अथवा न इति भविष्यति इति तात्पर्यम्। अत्र पश्यामः एषः सन्धिः कथं भवति। पूर्ववर्णे न, न अथवा न यदि भवति, किन्तु अयं पूर्ववर्णः ह्रस्वपूर्वकः आवश्यकः। ह्रस्वपूर्वकः न अथवा न अथवा न यदि अस्ति, परवर्णे यदि कश्चित् स्वरः अस्ति, तर्हि तत्र मध्ये नकारः आगच्छति अथवा नकारः आगच्छति अथवा नकारः आगच्छति। यथा पश्यामः तिर्यङ् अत्र। तिर्यक् इत्युक्ते वक्रम् इति अर्थः। तिर्यङ् इति अस्ति। एषः ङकारः ह्रस्वपूर्वकः अस्ति। अत्र यः यकारः अस्ति तत्र ह्रस्व अकारः अस्ति। अतः ह्रस्वपूर्वकः एषः ङकारः अस्ति। तदनन्तरम् अत्र इत्यत्र स्वरः अस्ति। अतः अत्र अतिरिक्तः एकः ङकारः आगच्छति। एषः एव आगमः। एवं यदा आगच्छति तदा अत्र द्विवारं ङकारः भवति। यथा अत्र अस्ति तिर्यङ् अत्र। अत्र ङ द्विवारम् अस्ति इत्युक्ते अतिरिक्तः ङकारः आगतः। एषः एव आगमः। एवमेव सुगण् ईशः। अत्रापि ह्रस्व अकारपूर्वकः णकारः अस्ति। तदनन्तरं ह्रस्व इकारः अस्ति, ह्रस्व ईकारः अस्ति। अतः अत्र अतिरिक्तः नकारः आगमिष्यति। तदा रूपम् एवं भवति सुगण्णीशः। सुगण्णीसः। अत्र अतिरिक्तः नकारः आगमरूपेण अस्ति। तृतीयमुदाहरणमस्ति सर्वस्मिन्। अत्र ईकारः इति ह्रस्ववर्णः, ह्रस्वपूर्वकः नकारः अस्ति। तदनन्तरम् अपि इत्यत्र अस्वरः अस्ति। अतः अत्रापि एषः नकारः आगच्छति। तदा एवं रूपं भवति सर्वस्मिन् अपि। अत्र
नकारः द्विवारं लेखनीयः, द्वित्वं भवति। ङमुडागम सन्धौ किं भवति इत्युक्ते नकारस्य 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 च द्वित्वं भवति, द्विवारं लेखनीयं भवति। किन्तु एषः न ह्रस्वपूर्वकः भवेत्, अनन्तरमपि ह्रस्वं भवेत्, ह्रस्ववर्णः भवेत्, तदा एषः सन्धिः भवति। इदानीं पुस्तके विद्यमानानि उदाहरणानि पठामः, अवगच्छामः च। ङमुडागमसन्धिः। अत्र वयम् उदाहरणानि पठामः। सर्वस्मिन्नपि देवः अस्ति। सर्वस्मिन् अपि। अत्र सर्वस्मिन् इति ह्रस्वपूर्वकः नकारः, तदनन्तरम् अपि इत्यत्र ह्रस्व अकारः अस्ति, अतः अत्र नकारः मध्ये आगतः, आगमः जातः, अतः सर्वस्मिन्नपि इति नकारः द्विवारम् अस्ति, अत्र द्वित्वम् अस्ति। बालकः रुदन् आगतः। रुदन् आगतः, रुदन् आगतः। अत्रापि ह्रस्वपूर्वकः नकारः, तदनन्तरम् अ इति ह्रस्वमस्ति, अतः नकारस्य आगमः जातः अस्ति। अस्मिन् औषधे उत्तमाः गुणाः सन्ति। अत्र पुस्तकस्थेषु उदाहरणेषु अत्र सर्वत्रापि नकारस्य उदाहरणम् अस्ति। तत् सर्वत्रापि द्विवारं लिखितमस्ति। नकारतः पूर्वमपि ह्रस्ववर्णः अस्ति, नकार अनन्तरमपि ह्रस्ववर्णः अस्ति, अतः अहं केवलम् उदाहरणानि पठामि, वयं मनसि स्थापयामः। एतस्मिन्नेव मार्गे तस्य गृहम् अस्ति। एतस्मिन् एव, एतस्मिन्नेव। सः हसन् अवदत्। हसन् अवदत्, हसन् अवदत्। सः सम्भाषणं कुर्वन्नेव प्राणान् अत्यजत्। कुर्वन् एव, कुर्वन्नेव। अत्रापि नकारस्य आगमः जातः। ते अगच्छन् इति केन उक्तम्? ते अगच्छन् इति। अगच्छन् इति अत्रापि नकारस्य आगमः जातः। तस्मिन् विश्वासः मास्तु भवतः। तस्मिन् विश्वासः, तस्मिन् विश्वासः मास्तु भवतः। अत्रापि नकारस्य आगमः अस्ति, तस्मिन् विश्वासः। पूर्वस्मिन् अध्याये एषः विषयः उक्तः अस्ति। पूर्वस्मिन् अध्याये, पूर्वस्मिन् अध्याये, अत्रापि नकारस्य द्वित्वम् अस्ति। अभ्यासे सन्धिपदं दत्तमस्ति, अस्माभिः सन्धिविच्छेदः करणीयः अस्ति। यथा प्रथमम् उदाहरणम् अस्ति, पश्यन्नेव, पश्यन् एव इति अस्माभिः सन्धिविच्छेदः करणीयः। एवमेव प्रत्यङ्गात्मा इति अस्ति। प्रत्यङ् आत्मा इति सन्धिविच्छेदः करणीयः। तथैव तृतीयम् उदाहरणमस्ति, उदङ् इह, उदङ् इह, उदङ् इह इति। द्वितीयविध अभ्यासः अस्ति, सन्धिविच्छेदः दत्तः अस्ति, अस्माभिः सन्धिः करणीयः अस्ति। यथा प्रथमम् उदाहरणमस्ति, श्रीमन् अम्बरीषः। अत्र एकः ह्रस्वपूर्वकः नकारः अस्ति, अनन्तरं ह्रस्वः अस्ति, अतः अत्रापि नकारस्य आगमः करणीयः, येन द्विवारं नकारः लेखनीयः भवति। श्रीमन् अम्बरीषः। एवमेव अत्र अभ्यासाः दत्ताः सन्ति। वयम् एवं द्विवारं लिखामः, आगमम् अपि कुर्मः, तदा पुनः पाठान्ते यद् उत्तरं दत्तमस्ति ततः स्वीयं लिखितम् उत्तरं वयं मेलयित्वा आत्मनः परिष्कारं कर्तुं शक्नुमः।